प्रचोदयात् स्वाहा सवित्रे विष्णवे विष्णेभ्यः इदं नमः ॐ इदं विष्णुर्दक्षिणे प्रेधानि दधे पदं समूढमस्य पां सुरे स्वाहा विष्णवे इदं नमः त्रीणि पदाभिषक्रमे विष्णुर्गोपादाभ्यः अतो धर्मान् धारयन् स्वाहा विष्णवे इदं नमः କିନ୍ତୁ ତୁ ଅଳ୍ପ ଅଳ୍ପ ଦେଖା ପାଣିଲା କରି କପଡ଼ା ସେଗୁଡ଼ାକ ପୋଡ଼ିବ ତାହେଲେ ଘିଅ ପଡ଼ୁଛି ବୁଝିଲୁ ମୁଦା ମୁଦା କରି ଲିଭିଯିବ ଯାହା ନେଉଛୁ ଆଗେ समवर्तताग्रे समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं या उतैमां तस्मै देवाय अभिषा विधेम ॐ अद्भ्यः संभृतः पृथिव्यैः रसाच्च विश्वकर्मणः समवर्तताधि अस्य त्वष्टा विदधत् रूपमेतिं भक्ताजिच्छेयं यत्सस्यादिदेव